श्रीत्रिपुरसुन्दरी स्तोत्रम्। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं। शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं। सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं। पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीं। पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं। षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीं। हरार्धभागनिलया मम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं। अष्टैश्वर्यप्रदामम्बा मष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं। नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं। काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं। शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं। सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं। पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीं। पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं। षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीं। हरार्धभागनिलया मम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं। अष्टैश्वर्यप्रदामम्बा मष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं। नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं। काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं। शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं। सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं। पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीं। पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं। षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीं। हरार्धभागनिलया मम्बामद्रिसुतां मृडां
हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदामम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीम् नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलया मम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलया मम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां
पद्मसम्भवसेविताम् पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीम् पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभाम् पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीम् षट्पुण्डरीकनिलयां षडाननसुतामिमाम् षट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीम् हरार्धभागनिलया मम्बामद्रिसुतां मृडाम् हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदामम्बा मष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीम् नवमाणिक्यमकुटाम् नवनाथसुपूजिताम् नवयौवनशोभाढ्याम् वन्दे त्रिपुरसुन्दरीम् काञ्चीवासमनोरम्याम् काञ्चीधामविभूषिताम् काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम् श्वेतपद्मासनारूढाम् शुद्धस्फटिकसन्निभाम् वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीम् शैलाधिराजतनयाम् शङ्करप्रियवल्लभाम् तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीम् सर्वभूतमनोरम्याम् सर्वभूतेषु संस्थिताम् सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीम् पद्मालयां पद्महस्तां पद्मसम्भवसेविताम् पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीम् पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभाम् पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीम् षट्पुण्डरीकनिलयां षडाननसुतामिमाम् षट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीम् हरार्धभागनिलया मम्बामद्रिसुतां मृडाम् हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदामम्बा मष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीम् नवमाणिक्यमकुटाम् नवनाथसुपूजिताम् नवयौवनशोभाढ्याम् वन्दे त्रिपुरसुन्दरीम् काञ्चीवासमनोरम्याम् काञ्चीधामविभूषिताम् काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम् श्वेतपद्मासनारूढाम् शुद्धस्फटिकसन्निभाम् वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीम् शैलाधिराजतनयाम् शङ्करप्रियवल्लभाम् तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीम् सर्वभूतमनोरम्याम् सर्वभूतेषु संस्थिताम् सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीम् पद्मालयां पद्महस्तां पद्मसम्भवसेविताम् पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीम् पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभाम् पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीम् षट्पुण्डरीकनिलयां षडाननसुतामिमाम् षट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीम् हरार्धभागनिलया मम्बामद्रिसुतां मृडाम् हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदामम्बा मष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीम् नवमाणिक्यमकुटाम् नवनाथसुपूजिताम् नवयौवनशोभाढ्याम् वन्दे त्रिपुरसुन्दरीम् काञ्चीवासमनोरम्याम् काञ्चीधामविभूषिताम् काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम्
श्वेतपद्मासनारूढाम् शुद्धस्फटिकसन्निभाम् वन्दे वाग्देवताम् ध्यात्वा देवीम् त्रिपुरसुन्दरीम् शैलाधिराजतनयाम् शङ्करप्रियवल्लभाम् तरुणेन्दुनिभाम् वन्दे देवीम् त्रिपुरसुन्दरीम् सर्वभूतमनोरम्याम् सर्वभूतेषु संस्थिताम् सर्वसम्पत्करीम् वन्दे देवीम् त्रिपुरसुन्दरीम् पद्मालयाम् पद्महस्ताम् पद्मसम्भवसेविताम् पद्मरागनिभाम् वन्दे देवी त्रिपुरसुन्दरीम् पञ्चबाणधनुर्बाण पाशाङ्कुशधराम् शुभाम् पञ्चब्रह्ममयीम् वन्दे देवीम् त्रिपुरसुन्दरीम् षट्पुण्डरीकनिलयाम् षडाननसुतामिमाम् षट्कोणान्तस्थिताम् वन्दे देवीम् त्रिपुरसुन्दरीम् हरार्धभागनिलया मम्बामद्रिसुताम् मृडाम् हरिप्रियानुजाम् वन्दे देवीम् त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदाम् अम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीम् वन्दे देवीम् त्रिपुरसुन्दरीम् नवमाणिक्यमकुटाम् नवनाथसुपूजिताम् नवयौवनशोभाढ्याम् वन्दे त्रिपुरसुन्दरीम् काञ्चीवासमनोरम्याम् काञ्चीधामविभूषिताम् काञ्चीपुरीश्वरीम् वन्दे देवीम् त्रिपुरसुन्दरीम् श्वेतपद्मासनारूढाम् शुद्धस्फटिकसन्निभाम् वन्दे वाग्देवताम् ध्यात्वा देवीम् त्रिपुरसुन्दरीम् शैलाधिराजतनयाम् शङ्करप्रियवल्लभाम् तरुणेन्दुनिभाम् वन्दे देवीम् त्रिपुरसुन्दरीम् सर्वभूतमनोरम्याम् सर्वभूतेषु संस्थिताम् सर्वसम्पत्करीम् वन्दे देवीम् त्रिपुरसुन्दरीम् पद्मालयाम् पद्महस्ताम् पद्मसम्भवसेविताम् पद्मरागनिभाम् वन्दे देवी त्रिपुरसुन्दरीम् पञ्चबाणधनुर्बाण पाशाङ्कुशधराम् शुभाम् पञ्चब्रह्ममयीम् वन्दे देवीम् त्रिपुरसुन्दरीम् षट्पुण्डरीकनिलयाम् षडाननसुतामिमाम् षट्कोणान्तस्थिताम् वन्दे देवीम् त्रिपुरसुन्दरीम् हरार्धभागनिलया मम्बामद्रिसुताम् मृडाम् हरिप्रियानुजाम् वन्दे देवीम् त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदाम् अम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीम् वन्दे देवीम् त्रिपुरसुन्दरीम् नवमाणिक्यमकुटाम् नवनाथसुपूजिताम् नवयौवनशोभाढ्याम् वन्दे त्रिपुरसुन्दरीम् काञ्चीवासमनोरम्याम् काञ्चीधामविभूषिताम् काञ्चीपुरीश्वरीम् वन्दे देवीम् त्रिपुरसुन्दरीम् श्वेतपद्मासनारूढाम् शुद्धस्फटिकसन्निभाम् वन्दे वाग्देवताम् ध्यात्वा देवीम् त्रिपुरसुन्दरीम् शैलाधिराजतनयाम् शङ्करप्रियवल्लभाम् तरुणेन्दुनिभाम् वन्दे देवीम् त्रिपुरसुन्दरीम् सर्वभूतमनोरम्याम् सर्वभूतेषु संस्थिताम् सर्वसम्पत्करीम् वन्दे देवीम् त्रिपुरसुन्दरीम् पद्मालयाम् पद्महस्ताम् पद्मसम्भवसेविताम् पद्मरागनिभाम् वन्दे देवी त्रिपुरसुन्दरीम् पञ्चबाणधनुर्बाण पाशाङ्कुशधराम् शुभाम् पञ्चब्रह्ममयीम् वन्दे देवीम् त्रिपुरसुन्दरीम् षट्पुण्डरीकनिलयाम् षडाननसुतामिमाम् षट्कोणान्तस्थिताम् वन्दे देवीम् त्रिपुरसुन्दरीम् हरार्धभागनिलया मम्बामद्रिसुताम् मृडाम् हरिप्रियानुजाम् वन्दे
देवीं त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदामम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीम् नवमाणिक्यमकुटाम् नवनाथसुपूजिताम् नवयौवनशोभाढ्याम् वन्दे त्रिपुरसुन्दरीम् काञ्चीवासमनोरम्याम् काञ्चीधामविभूषिताम् काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम् श्वेतपद्मासनारूढाम् शुद्धस्फटिकसन्निभाम् वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीम् शैलाधिराजतनयाम् शङ्करप्रियवल्लभाम् तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीम् सर्वभूतमनोरम्याम् सर्वभूतेषु संस्थिताम् सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीम् पद्मालयां पद्महस्ताम् पद्मसम्भवसेविताम् पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीम् पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभाम् पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीम् षट्पुण्डरीकनिलयां षडाननसुतामिमाम् षट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीम् हरार्धभागनिलया मम्बामद्रिसुतां मृडाम् हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदामम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीम् नवमाणिक्यमकुटाम् नवनाथसुपूजिताम् नवयौवनशोभाढ्याम् वन्दे त्रिपुरसुन्दरीम् काञ्चीवासमनोरम्याम् काञ्चीधामविभूषिताम् काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम् श्वेतपद्मासनारूढाम् शुद्धस्फटिकसन्निभाम् वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीम् शैलाधिराजतनयाम् शङ्करप्रियवल्लभाम् तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीम् सर्वभूतमनोरम्याम् सर्वभूतेषु संस्थिताम् सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीम् पद्मालयां पद्महस्ताम् पद्मसम्भवसेविताम् पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीम् पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभाम् पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीम् षट्पुण्डरीकनिलयां षडाननसुतामिमाम् षट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीम् हरार्धभागनिलया मम्बामद्रिसुतां मृडाम् हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदामम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीम् नवमाणिक्यमकुटाम् नवनाथसुपूजिताम् नवयौवनशोभाढ्याम् वन्दे त्रिपुरसुन्दरीम् काञ्चीवासमनोरम्याम् काञ्चीधामविभूषिताम् काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम् श्वेतपद्मासनारूढाम् शुद्धस्फटिकसन्निभाम् वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीम् शैलाधिराजतनयाम् शङ्करप्रियवल्लभाम् तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीम् सर्वभूतमनोरम्याम् सर्वभूतेषु संस्थिताम् सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीम् पद्मालयां पद्महस्ताम् पद्मसम्भवसेविताम्
पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलया मम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलया मम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलया मम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां
शुद्धस्फटिकसन्निभाम् वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलया मम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बा मष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलया मम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बा मष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलया मम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं
अष्टैश्वर्यप्रदामम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलया मम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवी त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलया मम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदामम्बामष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी स्तोत्रम् श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। ॐ श्रीत्रिपुरसुन्दर्यै नमः।